श्री गणेश श्रीगणेशपञ्चरत्नस्तोत्रम् मुदाकरात्तमोदकं सदा विमुक्तिसाधकम् कलाधरावतंसकं विलासलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नता शुभाशुनाशकं नमामितं भीकरं। न विनायकम् न तेतरातिभीकरं न वोदितार्कभास्वरम् न मत्सुरारिनिर्जरं न ताधिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरम् महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरम् दरेतरोदरं वरं वरे भवक्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करम् मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम् कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तिकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् रुदन्तरे निरन्तरं वसन्तमेव योगिना तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेशपञ्चरत्नमादरेण योऽन्वहम् प्रजल्पति प्रभातके हृदिस्मरन् गणेश्वरम् अरोगताम् अदोषतां सुसाहितिं सुपुत्रतां समीहितायुरष्टभूतिमभ्युपैति सोचिरा इति श्रीशङ्कराचार्यविरचितं श्रीमहागणेशपञ्चरत्नस्तोत्रं सम्पूर्णम्